वद्यथर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपतस्थु कासित्वं महादेवीति सब्रवीदहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विद्यानाविद्याये अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणावुभो बिभर्मि अहं मिन्द्राग्नि अहमश्विनावुभौ अहं सोम त्वष्टरं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहद्रात्रि संगमनी वसुना चिकितुषीद्रदुमायज्ञयाना अहं सुवे पितरमस्य मूर्धन्मम योनिर्पस्वन्तः समुद्रे एवं वेद सदैवी सम्पदमाप्नोति ते देवा ब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मतां नामदिनिवर्णां तपसा ज्वलन्ती वैरोचनीं कर्मफलेषु जुष्टम् दुर्गां देवीं शरणं प्रपद्यामहे असुरान् नाशयित्रे ते नमः देवी वाचमजनयन्त देवास्तां विश्वरूपः पशवो वदन्ति सा नो मन्द्रे शमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमाम पावनां शिवाम् महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्हि जनिष्ठदक्षया दुहिता तव तां देवान् वजायन्त भद्रामृतबन्धव कामो योनि कमला वज्रपाणिर्गुहाः सा मातरिष्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुचैषा विश्वमातादिविद्यो पाशात्मशक्ति एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या
तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषा पञ्चाशद्वर्णा सैषैकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवा सोमपाश्च सैषा यातु धानासुरा रक्षांसि पिशाचा यक्षाप्सिद्धः सैषा सत्त्वं रजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमणवा सैषा ग्रहनक्षत्रज्योतिंषी कलाकाष्ठादिकालरूपिणी तामहं प्रणोमि नित्यम् पापापहारिणीं देवीं भक्तिमुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवाम् व्यधिकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतय शुद्धचेतसः ध्यायन्ति परमानन्दम्याज्ञानां पुराशयः वाग्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितम् सूर्यो वामश्रोत्रविंसम्मत्मष्टात् तृतीयमम् आनायिनीन सन्दश्मो वायुष्ट्यादनयुक्ततव ऋच्चेलमानपोरः सन्महदानन्दवायकः यत्पुण्डरीकहत्यस्थां प्रातः सूरिसम्प्रभा काशङ्कुशवरां संवां वरदाभयहस्तकाम् त्रिनेत्यो मृत्युव्यसनां भक्तितोमारघों भजे नमावित्तु नमो देवीं महाभयविदाशिनीं महानतपशबलीं विदेव्यथर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपतस्थु कासित्वं महादेवीति सब्रवीदहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विद्यानाविद्याये अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणावुभो बिभर्मि अहं इन्द्राग्नि अहमश्विनावुभौ अहं सोम त्वष्टरं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत्त प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते
पदमाप्नोति ते देवा ब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां कामदिनिवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टम् दुर्गां देवीं शरणं प्रपद्यामहे असुरान् नाशयित्रे ते नमः देवी वाचमजनयन्त देवास्तां विश्वरूपः पशवो वदन्ति सा नो मन्द्रे शमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमाम पावनां शिवाम् महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्हि जनिष्ठदक्षया दुहिता तव तां देवान् वजायन्त भद्रामृतबन्धव कामो योनि कमला वज्रपाणिर्गुहाः सा मातरिष्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुचैषा विश्वमातादिविद्यो पाशात्मशक्ति एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषा पञ्चाशद्वर्णा सैषैकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवा सोमपाश्च सैषा यातु धानासुरा रक्षांसि पिशाचा यक्षाप्सिद्धः सैषा सत्त्वं रजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमणभा सैषा ग्रहनक्षत्रज्योतिंषी कलाकाष्ठादिकालरूपिणी तामहं प्रणोमि नित्यम् पापापहारिणीं देवीं भक्तिमुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवाम् व्यधिकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मयतय शुद्धचेतसः ध्यायन्ति परमानन्दम्याज्ञानाम्बुराशयः वाग्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितम् सूर्यो वामश्रोत्रविंसम्मत्विष्टात्रतीयमम् कानायिनीन सन्दश्मो वायुष्ट्यादनयुक्ततव दृच्छेलमानमोरहत् सन्महदानन्दवायकः यत्पुण्डरीकहत्यस्थां प्रातः सूरिसम्प्रभा काशङ्कुशधरां सौ